तीर्थंकर जय जया देवी मे सुखं दद्य। जय दुर्दिविनाश्रमस्ते वरमं याम्बोज सूर्य नमस्ते। स्मरदर्पार नमस्ते वरगुणचिन्तामणिधर नमस्ते। ओम पूर्ण स्वर्ण पीठे पांडकनाम शपके जन्माभिषेकोत्सवे देवेन्द्रे सुंदर संसार संबातो जिनेश्वर। शुभमते सुचंग्रस्पहार प्रातिहार्या प्रणमे मानव दिवानिपाशा भूषः श्री शांतिनाथः प्रतित गुणगणा रमिलस्कम्याः पातो श्रेय। कलापकल सुचे सचित गण्य पुण्य पुण्याः श्रद्धनः पूजा गुणमणिनमकस्थानकं जनसंगम श्रीनाभे योजन शम्भवाः विमलन्धर्माः चन्दत्कशान्तिकुन्तु शुजुमति शीतलवासपूज्याः मल्ली श्रियं सोज्जलचिरचिरन्दनो पार्श्वनेमि श्री वीरचदेवः प्रेतो चतुर्शमङ्गलानि ओं जया श्रीमद्राज भूमण्डलाचर्यमः वादवादीश्वराय वादीपितमः सकल विद्वज्जनः सार्वभौमकवृद्धावलिव्रजमन्दिरं पुस्तकचकुन्दकुन्दाद्य देश गणग्रगण्यरं कुष्माण्डिदेवे लब्धवरप्रसन्नं चामुण्डराय पादरविराजमन्दनं बल्लाळराय जीवरक्षपालकरं श्रीमन्नाः निजगडिकस्थान दिल्ली कनकाद्रीश्वरपुरः सुधापुर संगीतप्रक्षेम वीणपुर श्रीमद्दः बेळगुळ सिद्धसिंहासनाधीश्वरः परम पूज्य जगद्गुरु स्वस्तिमद विनमहाचार्य कीर्तिविनाथस्वामी नामदेस्यः तपो राजमितं महारभस्य च सहस्रदानदत्तावदनः कंडस्फटिका जनजनचैतिलकोदारि कुदृणहां श्रीजनगन्धोदकसन्दोः पवित्रकृतङ्गमाङ्गानहां सम्यक् तोलङ्कृत समस्ताचार्य परमेश्वर समस्य परम पूज्याचार्य श्रीः सुविसागरजी महाराज और नामदेस्य तस्य चतुस्संगस्यः परम पूज्याचार्य श्री वर्धमान सागरजी महाराज और नामदेस्य तस्य चतुस्संगस्यः समस्त उपाध्याय परमेष्ठ समस्य सर्वसार परमेष्ठ समस्य समस्तारिका समस्य समस्त माताजी समस्य समस्त क्षुल्लकाक्षुल्लके समस्य परम पूज्य जगद्गुरु श्रीमद बिरमः चार कीर्तिपणाचपट स्वामी जो नाम श्री सोलापुर निवासी श्री राजकुमार वीरचंद शाह और नामरेस्य तस्मस्य अहमदाबाद निवासी श्री नरेश श्री शाह और नामरेस्य तस्मस्य पुणे निवासी श्री अंशु भाई शांतिनाथ कांते और नामरेस्य तस्मस्य दिल्ली निवासी श्री एस सी जैन और नामरेस्य सरोज जैन और नामरेस्य तस्मस्य चेन्नई निवासी श्री आचार्य श्री शांति सागर महाराज और नामरेस्य तस्य तत्संग श्री जयपुर निवासी श्री सुमिर चंद जैन और नामरेस्य देवर्षिणी श्री आदित्य सर्व नामरेस्य तस्मस्य नागनौर निवासी श्री अभिनंदन जैन और नामरेस्य तस्मस्य बोरगांव निवासी श्री अभिनंदन पाटिल और नामरेस्य उत्तम पाटिल और नामरेस्य हुब्बल्ली निवासी पद्मावती पाटिल और नामरेस्य सांगली निवासी पार्श्व प्रमोद गांधी और नामरेस्य सूरत निवासी विनीता संजय लक्ष्मी और नामरेस्य परिव्य वेदांत जी जोशी परिवार और नामरेस्य तस्य कुटुंबस्य श्रीमान गुरु श्री आगम पाटिल और नामस्य आराध्य भिन्दांगी तस्मस्य वीर पाटिल और नामरेस्य श्री दिल्ली निवासी प्रीति अशोक जैन और नामरेस्य तस्मस्य पुण्यरिद्देश श्रीमद् बाहुबलिचंद्र पूजाभिषेकोत्सवे सावधानः भवन्तु। येनो धृतं भव्यजगब्धवाब्धैः रुदन्तमिनः दुरन्तमिनः पूर्णार्थमर्हन्तमयावृशक्तं तं पूर्णकुम्भं मयमुद्धरामः इति देवः कलशोद्धारणं करोमि देहि स्वाहा। यज्ञानादिमहत्त्वनिर्जिनमः त्वाकासमित्यांबश व्याजात्मं विसङ्गकैर् जिनमिष्टता विशताः शङ्ककैः अच्छाडेरभिशीतले सुमधुरैः तीर्थोपनीतजलैः शान्त्याप्याटिकवारिमूर्तिमलगं देवं जनं स्नापयि। बोले गुमटेश्वर बाहुबली भगवान की। श्री जी का अभिषेक करें हम नित शुद्ध जलधारा, जलधाये पाप हमारा। श्री जी का अभिषेक करें हम नित शुद्ध जलधारा, जलधाये पाप हमारा। ओम ह्रीं श्रीं क्लीं ऐं मरं वं मं अं मं सं सं तं तं पं पं सं सं झीं क्षीं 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 द्रां द्रां द्रीं द्रीं द्राव्य द्राव्य देवार्ष्मद् बाहुबली परमजनदेवाय दिव्यमः पवित्रतरः जलाभिषेकं करोमि ते स्वाहा। महत्व निर्जन महत्व का समित्यांबुषाः। व्याजात्मं विशङ्ककैरजनमिष्टता विशदाशङ्ककैः अच्छाडैरभिशीतले समुद्रे तीर्थोपनीते जलैः शान्त्याप्याटिकमारे मूर्तिमलगं देवं जनस्नापहि। देवादिष्मद्बाहुबले परमजनदेवाय दिव्यमः पवित्रतरः जलाभिषेकं करोमि ते स्वाहा। व्याजात्मं विशङ्ककैरजनमे या विश्रुताशङ्ककैः अच्छाडैरभिशीतले समुद्रैः तीर्थोपनीते जलैः शान्त्याप्याटिकमार्यमूर्तिमनगं देवं जनं स्नापहि। ॐ ह्रीं श्रीं क्लीं ऐं हरं बं मं अं मं सं सं तं तं पं पं सं सं चीं क्षीं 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 द्रां द्रां द्रीं द्रीं द्राव्य द्राव्य देवारिष्मद्बाहुबले परमजनदेवाय दिव्यमः। ॐ ह्रीं श्रीं क्लीं ऐं हरं बं मं अं मं सं सं तं तं पं पं सं सं चीं क्षीं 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 द्रां द्रां द्रीं द्रीं द्राव्य द्राव्य देवारिष्मद्बाहुबले परमजनदेवाय दिव्यमः अर्धचूर्णाभिषेकं करोमि ते स्वाहा। संसिद्ध्य शुद्ध्या परिहार शुद्ध्या कर्पूर समे श्रुतचन्दनेन जिनेन्द्रदेव सुरपूजितस्य मिलेपनं चार करोमि भक्त्याः। त्रयं तव विभक्तशशाङ्ककान्तां मुच्चे स्थितं स्थगित भानुकरप्रतापं मुक्ताफलप्रकरजालविरुद्धशोभं प्रख्यापयत्रिजगतं परमेश्वरत्वम्। ॐ ह्रीं श्रीं क्लीं अयमनहं देवादिदेव श्रीमद्बाहुबली परमजनदेवाय दिव्यमः चतत्र स्थापनं करोमिति स्वाहा। परिमळ विविध वर्णद कुसुमरोष्टि माडवे पूज्य जिनपन पाद कमलके ಎರಗಿ ಗುಣ ನಿಧಿ ಬೇಡವೆ पूज्य जिनपन पाद कमलके ಎರಗಿ ಗುಣ ನಿಧಿ ಬೇಡವೆ ಲೋಕ ಪೂಜನೆ ಆತ್ಮ ನಿಮ್ಮೈ ರಾಶಿ ಗುಣ ಕೊಂಡಾಡುವೆ। ನಮಃ ಸಿದ್ದೇಭ್ಯಃ ಓಂ ನಮಃ ಸಿದ್ದೇಭ್ಯಃ ಓಂ ನಮಃ ಸಿದ್ದೇಭ್ಯಃ। ಶ್ರೀಖಂಡೋದ್ಭವಕರ್ದಮೇ ಸುರಚುರೈಃ ಕರ್ಪೂರಚೂರ್ಣಿರ್ಮಿತೇ ಸಮ್ಮಿಶ್ರೇ ರತಗಂಧರರ್ನದನದೀ ಕಾಸಾರಗೋಪಾದುಭೀಂ ಪಾತೋಭಿ ಪರಿಪೂರಿತೇನ ಕಲಶೈಃ ನಾಂತ್ಯಸ್ಮಿನೇರ್ನಾತ್ಮನಾಂ ಶಾಂತೇರ್ಥಂ ಮಹಾಶಾಂತಿಮಂತ್ರಬಡಬೇ ದೇವಂ ಜಿನುಂ ಸ್ನಾಪಹಿ। ಓಂ ಕರ್ಪೂರ ಕಾಶ್ಮೀರ ಗುರಮಲಯಜಾದಿ क्षोद्रद्रव्यमिश्रणेन स्वर्णरेणीयमानः कञ्चकिञ्जलिकाः पुञ्जमुद्रितसदिलासिनी विलोलोचननीलनीरज जलदपरिपूरितैः परिपूरितसकलज्जाद्घ्राणवरबन्धरसौगन्धैः अन्धीकृताभिरमेष्टतैः मकुम्बा सन्धारिते ध्याधिपदानगन्धे बन्धुप्रबम्बो वृतं मथगातिबन्धं गन्धोदके जिनपदे स्थापयामि शान्तिम्। ॐ ह्रीं श्रीं क्लीं अयमर्हं वं मं हं मं सं सं तं तं पं पं ज़ं ज़ं जिं शिं शिं क्षीं द्रां द्रां द्रीं द्रीं द्राव्य द्राव्य। नमो अर्हते भगवते श्रीमते ॐ ह्रीं क्रों चतुसंगस्य पापं कंड कंड अनहना दह दह पच पच पाच्य पाच्य कुट कुट शिरशिग्र ज़ं वं वा पा अहः क्षां क्षीं क्षों क्षीं क्षयं क्षों क्षवं क्षं क्षः क्षीं ब्रां ह्रीं ह्रूं द्रां द्रीं द्राव्य द्राव्य। नमो अर्हते भगवते श्रीमते ट ट ट टः श्रीरस्तु तदास्तु सिद्धिरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु। कल्याणमस्तु स्वाहा। ओम निखिल भुवन भवन मंगले भूत जनमने समय संप्राप्तः वरभिन्न कर्पूर कलाग्र कुंकुमार्चंदनाः सुगंधे बंधर गंध द्रव्य समार सुमंद मधुर मगल दिगंतराला व्याप्त सौरभातिशय समाकृष्ट समाज कपलतल विगलिता मधुकर निकरत परमेश्वर पवित्रतर गात्र स्पर्शन मात्र भूत भगवतीं गंधोदकं धारावर्षण शेषमरं दिनं शांतिं करोतु तदास्तु कान्तिमाविष्करोतु करणं प्रादुकरोतु सौभाग्यं सन्तनोतु आरोग्यं मातनोतु संपदं सम्पादयतु विपदं मासयतु यश विकासयतु मनप्रसादयतु आर्द्रागेतु श्रीं श्लाघयतु शुद्धिं शुद्धयतु बुद्धिं विवर्धयतु श्रेयं पुष्णातु प्रत्यां पुष्णातु अनमतं निवारयतु मनोरथं परिपूरयतु परमस्वकाणमिदं परममङ्गलविदं परमपावनविदं स्वस्तितुनः स्वस्तिर्मजिङ्क्षिमं सह अस्यावोस नमः स्वाहा। ओम नमो रते भगवते श्रीमते त्रैलोक्यनाथाय गाते कर्म विनाशनाय अष्टमहाप्रात्यहारि सहिताय चतुर्विंशत्यातिशयसहिताय नवकेललब्धे समन्विताय दशविष्णुसंयुक्ताय देवादिदेवाय धर्माचकृतीश्वराय धर्मोपदेशकराय चमरावैरोचना जितेन्द्र प्रभुतेन्द्र समेत मेरुगिरि शिखर शेखरि भूत पाण्डगशिलातिलेनः गन्धोदक परिपूरितर्गाविचित्रमणिमङ्गलकलशैः त्रैलोक्य परमेश्वरि नमामि शेच्यामि। हं मं जिंक्षण अयं रं क्लीं ह्लूं द्रां दीं द्रावि नमः स्वाहा। ओम नमो रते भगवते श्रीमते श्रीमद् चतुर्विंशति तीर्थंकर परम जनेवाय श्रीमद् तीर्थंकराय श्रीमद् परम जनदेवाय श्रीमद्रत्नतलंकृताय दिव्यतेजोमूर्ति नमः। प्रभामण्डलमण्डिताय द्वादशगण परमेशिताय शुक्लधान पवित्राय सर्वज्ञाय स्वयंभवे सिद्धाय बुद्धाय परमात्मने परमसुखाय तिलकमिताय अनंत संसार चक्र प्रवर्धनाय अनंत ज्ञानाय अनंत दर्शनाय अनंत वीर्याय अनंत सुखाय सिद्धाय बुद्धाय त्रैलोक्यशंकराय सत्यज्ञानाय सत्यब्रह्मणे धरणेन्द्र फडामण्डलमण्डिताय उपसर्ग विनाशनाय गाते कर्मक्षेङ्कराय अजराय अमराय भवाय चतुस्संगस्य समस्त आचारोपद्य सुरसार परमेश्वर समस्य समस्त हारिका समस्त समस्ताक्षुलकाक्षुलके समस्य परम पूज्य जगद्गुरु स्वश्रीमद् नमः। चार कीर्तिपणिताचूड स्वामी और नाम देस्य समस्त जन नमः श्री बोरगावण्य श्री अभिनंदन पाटील और नाम से उत्तम पाटील और नाम देस्य हुब्बळ्ळी निवास श्री पद्मावती पाटील और नाम देस्य सांगली निवास श्री पार्श्व प्रमोद गांधी और नाम देस्य तस्मै श्री सूरत निवासी नः श्री विनीता संजय लक्ष्मी और नाम देस्य परिजनो नाम से वेदांत जी दोषी परिवार और नाम देस्य तस्य कुटुंबस्य महागुरु निवास श्री आगम पाटील और नाम से आराध्य भिनंगे और नाम देस्य तस्य कुटुंबस्य वीर पाटील और नाम देस्य तस्य कुटुंबस्य आलोक जैन नाम देस्य आगम जैन नाम देस्य तस्य कुटुंबस्य गोष्ठगुणन्तः समस्त श्रावक श्राविके भावजननः अपमृत्युं चिनचिन्द बिदविन्द अन्तकामं रतिकामं बलिकामं क्रोधं पापं वैरं वायुधारणं अग्निभयं सर्वभयं सर्वराजभयं सर्वचोरभयं सर्वदुष्टभयं सर्वसर्पभयं सर्वरुश्चिकभयं सर्वग्रहभयं सर्वादित्यमहाग्रदोषं सर्वचन्द्रमहाग्रदोषं सर्वकुजमहाग्रदोषं सर्वबुधमहाग्रदोषं सर्वगुरुमहाग्रदोषं सर्वशुक्रमहाग्रदोषं सर्वशनिमहाग्रदोषं सर्वराहुमहाग्रदोषं सर्वकेतुमहाग्रदोषं सर्वदोषं सर्व आदिव्याधिं सर्वक्षामडामरं सर्वपरमन्त्रं सर्वात्मगातं सर्वपरगातं सर्वकुक्षिरोगं सर्वाक्षिरोगं सर्वशिरोरोगं सर्वजररोगं सर्वनरमारीं सर्वगजामारीं सर्वशमारीं सर्वमैषमारीं सर्वजमारीं सर्वसस्यमारीं सर्वधान्यमारीं सर्ववृक्षमारीं सर्वगुल्ममारीं। सर्वलतामारीं सर्वपत्रमारीं सर्वपुष्पमारीं सर्वफलमारीं सर्वराष्ट्रमारीं सर्वदेशमारीं सर्वविषमारीं सर्वक्रूररोगभयवेतलशाकिनि डाकिनि भयं चिच्छिन्न ब्रबिन्द सर्ववेदनीयं सर्वमोहनीयं सर्वापस्मारं सर्वदुर्गभम्। ॐ सुदर्शनेक्षः महाराजाधिराज चक्रविक्रम सर्वतेजबलशौर्यवीरवशं कुरु कुरु सर्वराजानन्दनं सर्वभव्यानन्दनं सर्वगोकुलानन्दनं सर्वजीवानन्दनं सर्वग्रामनगरकेटकरमण्डं भडम्ब पत्तन द्रोणमुखाचनन्दनं कुरु कुरु सर्वलोका सर्वदेश सर्वसत्त्वशं कुरु कुरु सर्वानन्दनं कुरु कुरु सर्वदुःखमनहरा दहरा पच पच पाचे पाचय कुट कुट शिरशीघ्र सर्वशमान्या हों पट्। यश्रं त्रिशूलोकेशं व्याधेन व्यसनवर्जितम् अभयं क्षेममारोग्यं स्वस्तिरस्तु विधीयते। कल्याणमस्तु कमलामुखे सदास्तु दीर्घायुरस्तु कुलगोत्रसमृद्धिरस्तु आरोग्यमस्तु मनाथफलाप्तिरस्तु भद्रं लज्जनपङ्गवभक्तिरस्तु। श्रीमज्जैनजिनाचर प्रकृतस्याद्वादरत्नाकराः सद्धर्मामृतचन्द्रशतगुरोः लावण्यरत्नाकराः मोक्षद्वारकवाटपाटपठनप्राध्यानरत्नाकराः भौमो भोरगुणकुरोजदैः योगेन्द्ररत्नाकराः मुक्तिश्रीवनिताङ्गरुद पुण्यरुत्पादकं नागेन्द्र तिरसेन्द्रचक्रपदवीः राज्याभिषेकोदकं सासज्ञानचरित्रदर्शनतः समृद्धिसम्पादकं कीर्तिश्चेसाधकं तव जनस्य स्नानस्य गन्धोदकम्। ॐ नमो रते भगवते श्रीमते प्रक्षिणा शेष दोषकल्मषाय देवतेजोमूर्ति नमः। श्रीमद्बाहुबली परमजनदेवाय शान्तिनाथाय शान्तिकराय सर्वरोगोपसर्गविनाशनाय सर्वप्रक्षुद्रोपद्रविनाशनाय सर्वक्षामढामरविनाशनाय ॐ भ्रां भ्रीं भ्रूं भ्रवं भ्रमरास्य अवसः अस्य यजमानस्य मम सर्वशान्तिं कुरु तुष्टिं कुरु पुष्टिं कुरु क्षेमकल्याणाहारारोग्याभीष्टसिद्धिं कुरु अष्टैश्वरसिद्धिं वृद्धिं कुरु कुरु नमः स्वाहा। सम्पूजकानां प्रतिपालकानां यतीन्द्रसामान्यतपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञा करोति शान्तिं भगवान् जिनेन्द्रः।